श्री गजेन्द्रमोक्षः। श्री शुक उवाच एवं विवशतो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राक् जन्मन्युशिक्षितं। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादि बीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परमास्परस्तं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितं आविद्यधिक्षाक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमिति तु कृतस्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः। न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीदृतम्। यथा नटस्याकृतभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकप्रथमप्रवणं वने भूतात्मभूतासुहृदा समे गतिः। न विद्यते यस्य न जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसंभवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोर्रूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय न च कर्मेण विपश्रिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नचिदूष्मपाय तत्सोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीता प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजापगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्ति इष्टां गतिमाप्नुवन्ति किं त्वा शिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाचन्ति ये वै भगवत्प्रपन्ना अद्यद्भुतं तच्चरितं सुमङ्गलं गायन्ति आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशामव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्मिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा
वेदालोकश्चराचराः नामरूपविभेदेन फलव्याचकलया कृता। यथार्चिसोऽग्ने सवितुर्गभस्तयो निर्यान्ति संयाति सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खान शरीर सर्गा स वै न देवासुरमर्त्यतिङ्ग न स्त्री न षण्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेषः जिजीविषेनाहमिहामुया किं मन्तर्बहिश्चावृत्तये भयोन्या इच्छामि कालेन कस्य विपल्लवश् तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मनजमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रणिष्यन्ति योगे शान्तनतोऽस्म्यहम् नमो नमस्तुभ्यमशह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये तदीन्द्रियाणामनवाप्यवर्तमने नायं वेद समात्मानं यच्चक्त्याह्यन्धिया हतं तं दुरत्यमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो बिभजलिङ्गविदाभिमाना नैति यदुपश्रीपुरनिखिलात्मकत्वात् तन्नाखिलामरमयो हरिराभिरासीत् तं वत्तदार्थमुपलभ्य जगन्निवास स्तोत्रं निशं दिविजय सहसस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः सोऽन्तः सरस्युर्बलेन गृहीत आर्तो दृष्ट्वा गरुत्तमतिहरिं छकोपात चक्रम् उत्क्षिप्य साम्बुजकरं गिरिमाः कृच्छान् नारायणाखिल गुरु भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहात् विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुचदुस्त्रियाणाम्। श्रीशुक उवाच एवं विवशतो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राक् जन्मन्युशिक्षितं। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परमास्पृष्टं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् आविद्यधिक्षाक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमिति तु कृतस्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितम् यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकप्रथमप्रवणम्बने भूतात्मभूतासुहृदा समे गतिः न विद्यते यस्य न जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसंभवाय यः स्वमायया तान्यनुकालमृच्छति
तस्मै नमः परेशाय ब्रह्मणे नन्दशक्तये अरूपायोर्रूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय न च कर्मेण विपश्रिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नत्यदूष्मपाय तत्सोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीता प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजापगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्ति इष्टां गतिमाप्नुवन्ति किं त्वा शिशुरात्यपि देहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थम् वाचन्ति ये वै भगवत्प्रपन्ना अद्यद्भुतं तच्चरितं सुमङ्गलम् गायन्ति आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशामव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकश्चराचराः नामरूपविभेदेन फलव्याचकलया कृता यथार्चिसोऽग्ने सवितुर्गभस्तयो निर्यान्ति संयाति सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खान शरीर सर्गा स वै न देवासुरमर्त्यतिङ्ग न स्त्री न षण्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेषः जिजीविषेनाहमिहामुया किं मन्तर्बहिश्चावृत्तये भयोन्या इच्छामि कालेन कस्य विपल्लवश् तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मनजमजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रणिष्यन्ति योगे शन्तनतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये तदीन्द्रियाणामनवाप्यवर्तमने नायं वेद समात्मानं यच्चक्त्याह्यन्धिया हतं तं दुरत्यमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो बिभजलिङ्गविदाभिमाना नैति यदुपश्रीपुरनिखिलात्मकत्वात् तन्नाखिलामरमयो हरिराभिरासीत्
तं वत्तदार्थमुपलभ्य जगन्निवास स्तोत्रं निशं दिविजय सहसस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः सोऽन्तः सरश्चुरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्तमतिहरिं छकोपात चक्रम् उत्क्षिप्य साम्बुजकरं गिरिमाः कृच्छान् नारायणाखिल गुरु भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहात् विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुःस्त्रियाणाम्। श्रीशुक उवाच एवं विवशतो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राक्जन्मन्युशिक्षितं। गजेन्द्र उवाच नमो भगवते तस्मै यत्एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परमास्पृष्टं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् आविद्यधिक्षाक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमिति तु कृतस्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितम् यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकप्रथमप्रवणं वने भूतात्मभूतासुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसंभवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोर्रूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय न च कर्मेण विपश्रिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नत्यदूष्मपाय तत्सोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीता प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजापगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिः स्वहृदये परिभाविताय
ज्ञानात्मने भगवते नमः ईश्वराय। यं धर्म कामार्थ विमुक्त कामा भजन्ते इष्टां गतिमाप्नुवन्ति। किं त्वा शिशुरात्यपि देहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम्। एकान्तिनो यस्य न कञ्चनार्थम् वाचन्ति ये वै भगवत्प्रपन्ना। अद्यद्भुतं तच्चरितं सुमङ्गलम् गायन्ति आनन्दसमुद्रमग्नाः। तमक्षरं ब्रह्म परं परेशामव्यक्तमाध्यात्मिकयोगगम्यम्। अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे। यस्य ब्रह्मादयो देवा वेदालोकश्चराचराः नामरूपविभेदेन फलव्याचकलया कृता। यथार्चिसोऽग्ने सवितुर्गभस्तयो निर्यान्ति संयाति सकृत्स्वरोचिषः। तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खान शरीर सर्गा। स वै न देवासुरमर्त्यतिङ्ग न स्त्री न षण्डो न पुमान् न जन्तुः। नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेषः। जिजीविषेनाहमिहामुया किं मन्तर्बहिश्चावृत्तये भयोन्या। इच्छामि कालेन कस्य विपल्लवश् तस्यात्मलोकावरुणस्य मोक्षम्। सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मनजमजं ब्रह्म प्रणतोऽस्मि परं पदम्। योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रणिष्यन्ति योगे शान्तनतोऽस्म्यहम्। नमो नमस्तुभ्यमशह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये तदीन्द्रियाणामनवाप्यवर्तमने। नायं वेद समात्मानं यच्चक्त्याह्यन्धिया हतं तं दुरत्यमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषम् ब्रह्मादयो बिभजलिङ्गविदाभिमाना। नैते यदुपश्रीपुरनिखिलात्मकत्वात् तन्नाखिलामरमयो हरिराविरासीत्। तं वत्तदार्थमुपलभ्य जगन्निवास स्तोत्रं निशं दिविजय सहसस्तुवभिः। छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः। सोऽन्तः सरश्चुर्बलेन गृहीत आर्तो दृष्ट्वा गरुत्तमतिहरिं छकोपात चक्रम्। उत्क्षिप्य साम्बुजकरं गिरिमाः कृच्छान् नारायणाखिल गुरु भगवन् नमस्ते। तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार। ग्राहाद्विपाटितमुखादरिणा गजेन्द्रम् सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम्। श्रीशुक उवाच एवं विवशतो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राक्जन्मन्युशिक्षितं। गजेन्द्र उवाच नमो भगवते तस्मै यत्तेतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि। यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं। योऽस्मात् परमास्पृष्टं प्रपद्ये स्वयं भुवम्। यस्वात्मनीदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम्। आविद्यधिक्षाक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमिति तु कृतस्नसो लोकेषु पालेषु च सर्वहेतुषु। तमस्तदासीद् गहनं गभीरं
यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितम् यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकप्रथमप्रवलम्बने भूतात्मभूतासुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसंभवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोर्रूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय न च कर्मेण विपश्रिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नतिदूष्मपाय तत्सोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमो लयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीता प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजापगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्ति इष्टां गतिमाप्नुवन्ति किं त्वा शिशुरात्यपि देहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थम् वाचन्ति ये वै भगवत्प्रपन्ना अद्यद्भुतं तच्चरितं सुमङ्गलम् गायन्ति आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशामव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकश्चराचराः नामरूपविभेदेन फलव्याचकलया कृता यथार्थिसोऽग्ने सवितुर्गभस्तयो निर्यान्ति संयाति सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खान शरीर सर्गा स वै न देवासुरमर्त्यतिङ्ग न स्त्री न षण्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेषः जिजीविषेनाहमिहामुया किं मन्तर्बहिश्चावृत्तये भयोन्या इच्छामि कालेन प्यस्य विपल्लवश् तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मनजमजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रणिष्यन्ति
योगेशं तनतोऽस्म्यहं। नमो नमस्तुभ्यमशह्य वेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये तदीन्द्रियाणामनवाप्य वर्तमने। नायं वेदसमात्मानं यच्चक्त्याह्यन्धिया हतं तं दुरत्यमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो बिभजलिङ्गविदाभिमाना नैति यदुपश्रीपुरनिखिलात्मकत्वात् तन्नाखिलामरमयो हरिराविरासीत् तं वत्तदार्थमुपलभ्य जगन्निवास स्तोत्रं निशं दिविजय सहसस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः सोऽन्तः सरश्चुर्बलेन गृहीत आर्तो दृष्ट्वा गरुत्तमतिहरिं छकोपात चक्रम् उत्क्षिप्य साम्बुजकरं गिरिमाः कृच्छान् नारायणाखिल गुरु भगवन् नमस्ते। तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहात् विपाटितमुखादरिणा गजेन्द्रम् सम्पश्यतां हरिरमुमुचदुस्त्रियाणाम्। श्रीशुक उवाच एवं विवशतो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राक्जन्मन्युशिक्षितं। गजेन्द्र उवाच नमो भगवते तस्मै यत्तेतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परमास्पृष्टं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् आविद्यधिक्षाक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमिति तु कृतस्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितं यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकप्रथमप्रवणं वने भूतात्मभूतासुहृदा समे गतिः न विद्यते यस्य न जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसंभवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोर्रूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय न स कर्मेण विपश्रिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय
सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नतिदूष्मपाय तत्सोभ विस्फूर्जितमानसाय नैष्कर्म भावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीता प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप गृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसंग विवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थ विमुक्तकामा भजन्ति इष्टां गतिमाप्नुवन्ति किं त्वा शिशुरात्यपि देहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थम् वाचन्ति ये वै भगवत्प्रपन्ना अद्यद्भुतं तच्चरितं सुमङ्गलम् गायन्ति आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशामव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकश्चराचराः नामरूपविभेदेन फलव्याचकलया कृता यथार्थिसोऽग्ने सवितुर्गभस्तयो निर्यान्ति संयाति सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खान शरीर सर्गा स वै न देवासुरमर्त्यतिङ्ग न स्त्री न षण्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेषः जिजीविषेनाहमिहामुया किं मन्तर्बहिश्चावृत्तये भयोन्या इच्छामि कालेन प्यस्य विपल्लवश् तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मनजमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रणिष्यन्ति योगे शान्तनतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये तदीन्द्रियाणामनवाप्यवर्तमने नायं वेद समात्मानं यच्चक्त्या ह्यन्धिया हतं तं दुरत्यमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो बिभजलिङ्गविदाभिमाना नैति यदुपश्रीपुरनिखिलात्मकत्वात् तन्नाखिलामरमयो हरिराभिरासीत् तं वत्तदार्थमुपलभ्य जगन्निवास स्तोत्रं निशं दिविजय सहसस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः सोऽन्तः सरश्चुर्बलेन गृहीत आर्तो दृष्ट्वा गरुत्तमतिहरिं छकोपात चक्रम् उत्क्षिप्य साम्बुजकरं गिरिमाः कृच्छान् नारायणाखिल गुरु भगवन् नमस्ते तं वीक्ष पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहात् विपाटितमुखादरिणा गजेन्द्रम् सम्पश्यतां हरिरमुमुचदुस्त्रियाणाम् श्रीशुक उवाच एवं विवशतो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राक् जन्मन्युशिक्षितं गजेन्द्र उवाच नमो भगवते तस्मै
यत् एतच्चिदात्मकं पुरुषायादि बीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परमास्परस्तं प्रपद्ये स्वयं भुवम् यस्वात्मनीदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् आविद्यधृक्षाक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमिति तु कृतस्नसु लोकेषु कालेषु च सर्वहेतुषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितं यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकप्रथमप्रवलम्बने भूतात्मभूतासुहृदा समे गतिः न विद्यते यस्य न जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसंभवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोर्रूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय न च कर्मेण विपश्रिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नत्यदूष्मपाय तत्सोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीता प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजापगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्ति इष्टां गतिमाप्नुवन्ति किं त्वा शिशोरात्यपि देहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थम् वाचन्ति ये वै भगवत्प्रपन्ना अद्यद्भुतं तच्चरितं सुमङ्गलम् गायन्ति आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशामव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्मिवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकश्चराचराः नामरूपविभेदेन फलव्याचकलया कृता यथार्चिसोऽग्ने सवितुर्गभस्तयो निर्यान्ति संयाति सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो
बुद्धिर्मनः खान शरीर सर्गा स वै न देवासुरमर्त्यतिङ्ग न स्त्री न षण्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता दशेषः जिजीविषेनाहमिहामुया किम् मन्तर्बहिश्चावृत्तये भयोन्या इच्छामि कालेन कस्य विपल्लवश् तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसाम् विश्वात्मनजमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रणिष्यन्ति योगेशं तनतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये तदीन्द्रियाणामनवाप्य वर्तमने नायं वेद समात्मानं यच्चक्त्याह्यन्धिया हतं तं दुरत्यमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो बिभजलिङ्गविदाभिमाना नैति यदुपश्रीपुरनिखिलात्मकत्वात् तन्नाखिलामरमयो हरिराभिरासीत् तं वत्तदार्थमुपलभ्य जगन्निवास स्तोत्रं निशं दिविजय सहसस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्रः सोऽन्तः सरस्युर्बलेन गृहीत आर्तो दृष्ट्वा गरुत्तमतिहरिं छकोपात चक्रम् उत्क्षिप्य साम्बुजकरं गिरिमाः कृच्छान् नारायणाखिल गुरु भगवन् नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुःस्त्रियाणाम्।